शिवसत्यायुक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वा माराध्यां हरिहर विरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृत पुण्यः प्रभवति पांसुं तव चरण पंके रुहभवं विरिंचि संचिन्वन् विरचयति लोकान् विकलं वहंत्येनं सौरिः कथमपि सहस्रेण शिरसा हरः संक्षुद्यैवं भजति भसितो धूलन विधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तवकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्र मुररिपुवराहस्य भवति पाणिभ्यामभयवरदो दैवतगणस्त्वमेकानैवासि प्रकटितवराभीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणत जन सौभाग्य जननी पुरा नारी भूत्वा पुररिपुमपि क्षोभमनय स्मरोऽपि त्वां नत्वा नदीनयन लेहेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय जगता पञ्चविशिखाः वसन्तः सामन्तो मलय मरुदामादनरथः तदाप्येकः सर्वं हिमगिरिसुते कामपि कृपामपाङ्गते लब्ध्वा जगदिदमनङ्गो विजयते काञ्चीदामो करिकलभकुम्भस्तदनता परिक्षुन्ना मध्ये परिणत शरच्चन्द्रवदना धनुर्बाणान् पाशं श्रुणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमधिदुराहो पुरशिका पिवाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिव पर्यङ्कनिलयाम् भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरी महिं मूलाधारे कमपि मणिपूरे हुतवहम् स्थितं स्वाधिष्ठाने हृदि मरुतमागासमुपरि मनोऽपि भ्रूमध्ये
सकलमपि भित्वा कुलपदम् सहस्रारे पद्मे सह रहसि पत्या विहरसि सुधाधारा सारैश्चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमद्युष्टवलयम् स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी पञ्चभिरपि प्रभिन्नाभिः शम्भोर्यवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशद्वसुदशकलाश्रत्रिवलय त्रिरेखाभिः सार्थम् तव शरणकोणाः परिणताः सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदारोग्योत्सुक्यादमललनायान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिशसायुज्य पदवीम् वर्षीयांसं नयनविरसं नर्मसुजडं तदापाङ्गालोके पतितमनुधावन्ति शतशः गणद्वेणीबद्धाः कुचकरचविसस्तसिजय हठात्रुण्यत्काञ्च्यो विगणिततुला युवतयः द्विसमधिक पञ्चाशदुदके उदासे द्वाषष्टिश्चतुरधिक पञ्चाशदनिले द्विविधिष्टस्त्रिंशन्मनपि च चतुषष्टिरिते मयूकस्तेषामप्युपरि तव पादाम्बुजयुगम् ज्योत्स्ना शुद्धां शिशियुत जटाजूटमकुटां वरत्रासत्राण स्फटिक घटिका पुस्तककरां सकृन्नत्वां नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्ष मधुरि मधुरीनाः प्रणितयः ीन्द्राणां चेतकमलवनबालातपरुचिम् भजन्ते ये सन्थकरिचिदरुणामेव भवती विरिञ्चि प्रेयस्यास्तरुणतर शृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वसिन्याद्याभिस्त्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः
सरणिभिः दिवं सर्वामुर्वी मरुणि मणिमग्ना स्मरति यः भवं त्यस्य त्रस्य द्वनहरिणशालीननयनाः सहोर्वस्यावस्याः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य दधो हरार्थं ध्याये द्यो हरमहिषिते मन्मथकलाम् न सद्यः संक्षोभं नयति वनिता इत्यति लघु त्रिलोकीमप्यासु भ्रमयति रवीन्दुस्तनयुगम् किरणनिकुरम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया शशि वैश्वानरमयीम् निषण्णाम् षण्णामप्युपरि कमलानाम् तव कलाम् महापद्माटव्याम् मृदितमलमायेव मनसा महान्तः पश्यन्तो दधति परमानन्दलहरी भवानि त्वं दासे मयि वितलदृष्टिं सकरुणा मिति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः दैवत्वं तस्मै निजसि निरसायुज्य पदवी मुकुन्द ब्रह्मेन्द्र स्फुट मकुट नीराजित पदाम् त्वया हृत्वा वामं वपुर परितृप्तेन मनसा शरीरार्थं शम्भोरपरमपि सङ्केहृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनम् कुचभ्यामानं ब्रह्म कुटिलशशि चूडालमकुटम् जगत्सूते धाता हरिरवति रुद्रक्षपयते तिरस्कुर्वन्नेतत्स्वमपि वपुरीश स्थिरयति सदा पूर्वः सर्वं तजिदमनुगृह्णाति च शिवः क्षणचलितयोर्भूरधिकयोः त्रयाणाम् देवानाम् त्रिगुणजनितानाम् तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता येते शश्वन्मुकुलितकरोत्तं समपुटाः
विरिञ्चि पञ्चत्वं व्रजति हरिराप्नोति विरतिम् विनाशं केनाशो भजति धनदो याति निधनम् वितन्द्री महेन्द्री विततिरपि सम्मीलित दृशा महासंसारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिप्रादक्षिण्यक्रमणमसनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणतृषा सपर्या पर्यायस्तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणी विपद्यन्ते विश्वे विदिशतमखाद्यादि विशद कराळं यक्ष्वेणं कबळितवत कालकलः न शम्भोस्तन्मूलं तव जननि ताटङ्क महिमा किरीटं वैरिञ्चं परिहर पुरःकैटभविदः कठोरे कोटीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते माद्याभिरभिदो निषेवे नित्ये त्वामहमिति सदा भावयति किमाश्चर्यम् तस्य त्रिनयन समृद्धिम् तृणयतो महासंवर्ताग्निर्विरचयति नीराजन विधिम् सकलमतिसन्धाय भुवनम् स्थितस्तत्तत्सिद्धि प्रसवपदतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धादखिल पुरुषार्थैकघटनाय स्वतन्त्रम् ते तन्त्रम् क्षितितलमवादीतरदिदम् क्षितिरधर विस्सीतकिरणः स्मरोऽहं सस्यक्रस्तदनुज परामारहरयः अमीहुल्लेखाभिस्तिसुभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवता लक्ष्मीं त्रित
हृदयमिदमादौ तव मनो निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धा शरवलयाः शिवाग्नौ जुह्वन्तः सुरभिहृतधाराहुति सतैः शिमिहिरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषीत्ययमुभयसाधारणतया स्थितसम्बन्धो वाम् समरसपरानन्दपरयो मरुदसि मरुत्सारधिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां नहि परो त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन भाभृशे चक्रस्थम् तपनशसि कोटिद्युतिधरम् परम् शम्भुम् वन्दे परिमिलितपार्श्वम् परचेतायमाराध्यन् भक्ता रविशसि सुचीनाम विषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकम् शिवं सेवे देवीमपि शिवसमानं व्यवसीताम् वयोः कान्त्यायान्त्यास्यसि किरण सारूप्यसरणे विधूतान्तर्ध्वान्त विलसति च गोरीव जगति समुन्मीरत्संवित् कमलमकरन्दैकरसिकम् भजेऽहं सद्वन्द्व किमपि महता मानसचरम् यदा लासानष्टानसगुणित विद्यापरिणतिर्यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पयैव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं ताञ्च समयाम् यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राय दृष्टिः शिशिरमुपचारं रचयति त्वन्तं शक्त्यातिमिरपरिपन्धि स्फुरणय स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणम् निषेवे
शान्तम् हरमिहिरतप्तम् त्रिभुवनम्। जगदिदम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितम् किरीटं देहैमं हिमगिरिषु कीर्तयति यः शौनासीरम् किमिति न निबध्नाति धिषण। धम्नोतु ध्वान्तरस्तुलितदलितेन्दीवरवनम् घनस्निग्धश्लक्ष्णम् चिकुरनि कुरुम्बम् तव शिवे यदीयम् सौरभ्यम् सहजमुपलब्धुम् सुमनसो वसम् यस्मिन्मन्वे वरमधनवाटी विटपिना। वदन सौन्दर्यलहरी परिवाह स्रोतःसरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरम् प्रबलगबरी भारतिमिर द्विषाम् वृन्दैर्वन्दीकृतमिव नवीनार्ककिरणम्। श्रीभिरनकैः परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिम् नरस्मेधे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरमदन चक्षुर्मधुलिहः। लावण्यद्युतिविमलमाभाति तव यद्वितीयम् तन्मन्ये मकुटघटितम् चन्द्रशकलम् विपर्यासन्यासादुभयमपि सम्भूय च मिदः सुजालेपस्यूतिः परिणमति राकाहिमकरः। भुवनभयम् भङ्गव्यसनिरे त्वदीये नेत्राभ्याम् मधुकररुचिभ्याम् धृतगुणम् धनुर्मन्ये संवेदनकरगृहीतम् प्रतिपदेः प्रकोष्ठे मुष्टौ च
स्थगयति निगूढान्तरमु मे अहन्मूते सव्यं तव नयनमर्कात्मकतया त्रिया मां वामं ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलित हे माम्बुजरुचिः समाधत्ते सन्ध्यां दिवस निशयोरन्तरचरी रुचिरयोध्या कुवलयैः कृपाधाराधारो किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्ता नाम व्यवहरण योग्या विजयते कमकरन्धैकरसिकम् कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम् अमुञ्चं तौ दृष्ट्वा तव नवरसास्वादतरलावसूया संसर्गादणिकनयनम् किञ्चिदरुणम् दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुतैव पक्ष्माणि दधति पुरा भेतुश्चित्तप्रसमरसविद्रावणफले इमे रविलासं कलयतः विभक्त्रैवर्ण्यं व्यतिकलितनीलाञ्जनतया विभाति त्वन्नेत्र त्रितयमिदमीशानदयिते पुनः स्रष्टुं देवान् द्रुहिण हरिरुद्रान् परितान् रजसत्त्वं बिभ्रत्तम इति गुणानां त्रयमिव कर्तुं नः पशुपति पराधीन हृदये दयामित्रैर्नेत्रैररुणधवल श्यामरुचिभिः नदसो नो गङ्गा तपनतनयेति ध्रुवमयम् त्रयाणां तीर्थानामुपनयसि संभेदमनघम् Oh,
प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणीधरराजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषस्तव दृशः मिलीयन्ते तो ये नियतमनिमेषाः सफरिकाः इयं च श्रीर्बद्धच्छदपुटकवाटं कुवलयं जहति प्रत्युषे निशि च विघटय्य प्रविशति दवीयां संदीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यदा वने वा हर्म्ये वा समकरनिपातो हिमकरः मगराजन्यतनये न केशामाधत्ते कुसुमसरकोदण्डकुतुकम् तिरश्चीनो यत्र श्रवणपदमुल्लङ्घ्य विलसन्नपाङ्गव्यासं नो दिशति शरसन्धानधिषणाम् फलितताटङ्कयुगलम् चतुश्चक्रम् मन्ये तव मुखमिदम् मन्मथरथम् यमारुव्यादृह्यत्यवनिरथमर्गे दुचरणम् महवीरो मारः प्रमदपतये सज्जतवते हरी कौशलहरी पिबन्त्या सर्वाणि श्रवणचुडुकाभ्यामनिरणम् चमत्कारश्लाघा चलितशिरस कुण्डलगणो झुणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असौ नासा वंशस्तु हिनगिरिवंशध्वज विटे त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ता शिशिरकर विश्वासगणिताः समृद्ध्यायस्तासां बहिरपि न मुक्ता मणिधरः प्रकृत्या रक्तायास्तव सुदति दन्तच्छदरुचेः प्रवक्ष्ये नादृश्यम् जनयतु फलम् विद्रुमलता न बिम्बम् तद्बिम्ब प्रतिफलन रागादरुणितम् तुला मध्यारोढुम् कथमिव न लज्जेत कलया
भवदन चंद्रस्य पिबता चकोराणामासीदति रसतया चंचु जडिमा ततस्ते सीतां सोरमृतलहरीमाम्ललुजयः पिबन्ति स्वच्छन्दं निसि निसि भृशं काञ्चिकधिया शान्तं पत्युर्गुणगणकधाम्रेडन जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासेनाया स्फटिकदृशदच्च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्य वपुषा दैत्यानपहृत शिरस्त्रैः कवचिभिर्निवृत्तैश्चन्दांस त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैश्च शिविशद कर्पूर सकला विलीयन्ते मातस्तव वदन ताम्बूल कबलाः गायन्ती विविधमपदानं पशुपते स्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैरपलपिततन्त्री कलरवां निजावीणां वाणी निचुळयति चोळेन निभृतम् करग्रेण स्पृष्टं तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भोर्मुखमुहुरवृन्तं गिरिसुते कदङ्कारं ब्रूमस्तव चुबुकमौपम्यरहितम् श्लेषा नित्यं पुरदयितुः कण्टकवती तव ग्रीवा धत्ते मुखकमलनासी श्रियमियम् स्वतश्वेता कालागरुबहुलजम्बालमलिना मृणाली लालित्यं वहति यदधोहारलतिका रेखास्तिस्रो गतिगमक गीतैक निपुणे विवाह व्यानद्ध प्रगुण गण संख्या प्रतिभुवः विराजन्ते नानाविध मधुर रागाकर भुवां त्रयाणां ग्रामाणां स्थिति नियम सीमान इवते ृद्वीनां तव भुजलतानां चतसृणां चतुर्भि सौन्दर्यं सरसिज भवस्तौति वदनैः नखेभ्यः सन्त्रस्यन् प्रथममधनादन्धकरिपोश्चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया Thank you.
कीर्णवरलिन रागं विहसता कराणां ते कांतिं कथय कथयाम कथमु मे कयाचिद्वा साम्यं भजतु कलया हंत कमलं यदि क्रीडल लक्ष्मी चरणतललाक्षारसचणम् समं देवी स्कन्दद्विवदनपीतं सनयुगम् तवेदं नखेदं हरतु सततं प्रश्नुतमुखम् यदा लोक्याशङ्काकुलितहृदयोः स जनकः स्वकुम्भो हेरम्बः परिमृशति हस्तेन झटिति अमूते वक्षो जावमृतरसमाणिक्य कुतुपौ सन्देहस्पन्दो नगपतिपताके मनसिनः पिबन्तौ तौ यस्मान् विदितवधू सङ्गरसिकौ कुमारावद्यापि द्विरदवदन क्रौञ्चदलनौ कुम्भ प्रकृतिभिः समारब्धाम् मुक्तामणिभिरमलाम् हारलतिकाम् कुचाभोगो बिम्बाधर रुचिभिरन्तस्य बलिताम् प्रतापव्यामिषाम् पुरदमयितुः कीर्तिमिव ते कन्ये हृदयतः पयः पारावारम् परिवहति सारस्वतमिव दयावत्या दत्तम् द्रविडसि सुरास्वाद तव यत्कवीनाम् प्रौढानामजनि कमनीयः कवयिता ज्वालावलिभिरवलीडेन वपुषा गभीरे तेनाभिसरसि कृतसङ्गो मनसि जः समुत्तस्थौ तस्मादचलतनये धूमलतिका जनस्ताम् जानीते जननि तव रोमावलिरिति शिवे कृशे मध्ये किञ्चित् तव जननि यद्भाति सुधियाम् विमर्दादन्मोन्यम् कुचकलशयोरन्तरगतम् तनूभूतम् व्योम प्रविशदिव नाभीम् कुहरिणीम् स्तनमुकुल रोमावलिलता कलावालम् कुण्डम् कुसुमशर तेजोहुतभुजः रतेर्लीलागानम् किमपि तव नाभिर्गिरिसुते बिलद्वारम् सिद्धेर्गिरिशनयनानाम् विजयते
दर्शन तट भरे लक्लमजुषो नमन मूर्ते नारी तिलक सेनकै स्तृण्यत इव चिरं ते मध्यस्य त्रुडित तडिनी धीर तरुणा समावस्थास्तेम्नो भवतु कुसरं शैलतनये। सद्यस्पिद्यत्तट घटित कूर्पासभिदुरौ कशन्तौ दोर्मूले कनक कलशाभौ कलयतः तवत्रातुं भङ्गादलमिति वलग्नं तनुभुवा त्रिधानद्धं देवि त्रिवळिलवलीवल्लिभिरिव करीन्द्राणां शुण्डान् कनककदलीकाण्डपटलीमुभाभ्यामोरुभ्यामुभयमपि निर्जित्य भवति पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निशंगो जंघेते विषमविसिखो बाढमकृत यदग्रे ललाटे भर्तारं चरणकमले ताडयति
जलमयम्
मरगतकरण्डं निबिडितं अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते स्वच्छरणयो सपर्या मर्यादा तरणकरणानां सुलभा तथा ह्येते नीता सिद्धमखमुखा सिद्धिमतुला तव द्वारोपान्तस्थितिभिरणिमाद्याभिरमरा भजन्ते न कवयः श्रियो देव्या होवान भवति पतिकैरपि धनैः महादेवं हित्वा प्रवसति सति नाम चर्वे कुचाभ्यामासङ्गः कुरवगतरो प्य सुलभः गिरामाहुर्देवीं द्रुहिण गृहिणीमागमविदो हरे पत्नीं पद्मां हरसहचरीमद्रितनया परब्रह्म महिषी कदा काले मातः कथय कलितालक्तकरसम् विवेयं विद्याधी तव चरणनिर्णे जनजलम् मूकानामपि च कविता कारणतया कदा धत्ते वाणी मुखकमलता मूलरसता सरस्वत्या लक्ष्म्या विधिहरि सपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपित पशुपासं व्यतिकरः रसं त्वद्भजनवान् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः स्तुतिरियम्